यज्ञेन यज्ञमयजन्त देवास्तानि सर्वाणि कृतमान्यासन्ना देहनागं महिमानः यजेन्द्रेत्र पूर्वे साध्या सन्ति देवः। ॐ राजाधिराजाय पृथय साहिने नमो वै श्रवणाय कुर्महे समे कामान काम कामाय मय्यो कामेश्वर वै श्रवणो दधातु। कुबेराय वै श्रवणाय महाराजाय नमः। ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः। अन्तःक्षरजुहूतेषु गुहायां विष्णूर्तषु त्वं यज्ञस्त्वं विषकारस्त्वम् इन्द्रस्त्वं विष्णुस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः सर्वमः एषानः सर्वविद्यानाम् ईश्वरः सर्वभूतानाम्। ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। म्हणा शुद्धलक्ष्मी शुद्धलक्ष्मी मोक्षलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी जयलक्ष्मी सरस्वती सरस्वती श्रीलक्ष्मी श्रीलक्ष्मी वरलक्ष्मी वरलक्ष्मी प्रसन्ना प्रसन्ना मम मम सर्वदा सर्वदा विद्याधनं विद्याधनं यशकीर्ति यशकीर्ति पुत्र पुत्र पौत्रादि पौत्रादि धन धन संपदा संपदा मंत्र मंत्र पुष्पांजलि पुष्पांजलि प्रधानेन प्रदानेन देहि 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 शंकरः सदा शङ्करः सदा देहि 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 शक्ते सदा शक्ते तव पादारविन्दयोः सुवर्णदिव्यमन्त्र पुष्पाञ्जलिं समर्पयामि। साम्बजे नमः पार्वती महादेव। गुरु पंचाचार्य महाराज की।